जाग्रतो दूरमुदैति दैवं तद् सुप्तस्य तथैवैति दूरंगमं ज्योतिषं ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु। येन कर्माण्यपशो मनीषिणो यज्ञे कुर्वन्ति विदथेषु धीराः यद पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसंकल्पमस्तु। यत् प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नाहृते किञ्चन कर्म क्रियते तन्मे मनः शिवसंकल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीत ममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसंकल्पमस्तु। यस्मिन् रुचः साम यजुगुंसि यस्मिन् प्रतिष्ठिता रतनाभाविवाराः यस्मिन् स चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसंकल्पमस्तु। तुषारथे ह्रस्वनिव यन्मनुष्याने नीयतेभिशुभिर्वाजिन इव हृत्प्रतिष्ठं यदचिरञ्जविष्ठं तन्मे मनः शिवसंकल्पमस्तु। येनेदं विश्वं जगतो बभूव ये देव अपि महतो जातवेदाः ते देवाग्निस्तदो वायुस्तत् सूर्यस्तदो चन्द्रमास्तन्मे मनः शिवसंकल्पमस्तु। ये नद्योः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद् व्याप्तं प्रजानां तन्मे मनः शिवसंकल्पमस्तु।
ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिभिः ये स्त्रोत्रे चक्षुषे संचरन्तं तन्मे मन शिवसंकल्पमस्तु। अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु। एकाच दश च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार बुधं चन्यर् बुधं च तन्मे मनः शिवसङ्कल्पमस्तु।